हरि ॐ नमस्ते रुद्रमन्यभूतोदैकवे नमः बाहुभ्यामुदते नमः जातिर्दृशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिशन्ताभिचाकसीः जामिकुं गिरिशन्तहस्ते विफर्ख्यस्तवे शिवाङ्कृताङ्कुर्माहि पुरुखं जगत शिवेन वज्रात्वा गिरिशाच्छावदामसि यथा नः सर्वामिज्जागतिष्मग्गुंसुमना असदादियवोचदधिवक्ता प्रथमो दैव्योऽभिकक अहिंश्च सर्वाञ्जमयसुगाटुजातधान्योदराशि पराशुभ यसविस्ताम्रो अरुण उत बभ्रुषु मङ्गलः जय चैनगुरुदरावितो दिक्षुश्रिताः सहस्रसो वैकागुहेड इमहे असौजो वस्त्रपतिनीलग्रीवो विलोहिता उदयनङ्गोपा गादृशन्नदृशन्नुदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथो जे असद्वानुहन्तेभ्यो करन्नमः प्रमुञ्च धन्व नस्तुयुराज्ञोर्जामाजाश्च ते हस्ते कवापराता भगवो बप विजयन्धनुः कवजिनो विशल्यो बाणमा।